कुर्वन्तु ते मङ्गलम्। झिल्ली झर्झरिका मृदङ्गपट भैरेश शङ्खध्वनि वीणाडम्बुरारवश्च पणपघण्टारवगर्गरः तालकाहाळि दुन्धुभि च तथा च वंशध्वनि रेते वाद्यगुणः सुघोषसहिता कुर्वन्तु ते मङ्गलम्। सावित्री सत्यभामा हिमकृतने जाम्बवती लोपमुद्रा सुभद्रा रुतति कमला रेवती रुक्मिणी रम्भा मेन च सुदशरप्रवन्ता जानकी प्राणपुत्री सर्वदेव्याः सकलभजता कुर्वन्तु ते मङ्गलम्। हरे ॐ भो दीपधाराय नमः। दीपधाराय नमः। दीपधाराय गच्छतम्। दीपधाराय सद्गन्धं नमः। दीपधाराय दन्ते पुष्पाणि पुषः। दीपधाराय सद्धूपदीपार्थे पुष्पं स्वाहा। ततः नैवेद्य नैवेद्यगन्धपुष्पं कुर्या भो दीपदेवरूपस्थ कर्मसाख्यं जावतं तावतं स्वस्तिर्भव। हरे ॐ। ततः हरे ॐ हस्ते ॐ कस्य चन्द्र নিজে লগে ॐ कश्यपस्य त्रायुषं जमदग्रे त्रायुषं जदेवना त्रायुषं तन्मे अस्तु त्रायुषं। ॐ हरे सिन्दूर चूड़ी रेडी। ॐ सिन्दूरे वा प्रधानस्य घांसवाचा प्रमेह पतन्ति जिह्वा क्रोतस्य धारा आरक्षणवाचे कष्टान्वे पुण्यमानः। हरे ॐ। ततः श्रीमहागणाधिपते नमः। ॐ हरे ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्मदन्ति प्रचोदयात्। श्रीमहागणाधिपते नमः। ॐ अपवित्र पवित्रो वा एतस्य मन्त्रस्य वामदर्शिषि विष्णुदेवता गायत्री पवित्रकरणे विनिग। ॐ अपवित्र पवित्रो वा सर्ववस्त्यङ्गद विवाह जस्मर पुण्डरीकाख्य सर्वान्तर शुचि पापहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां पुण्डरीकाख्य सर्वपापहर हरे सर्वक्लेशहर हरे सर्वदुःखहर हरे। ॐ वटुमन्त्रस्य ब्रह्मर्षि दैवी गायत्री ब्रह्मा विष्णु महेश्वर देवताः अद्य पूजा कर्मणे विनियोग। ॐ ह्रीं श्रीं वटुकाय नमः। ॐ तमेव ब्रह्मा तमेव विष्णु तमेव परसत वटु सर्वात्मन नमः। अथ श्रीकुष्माश्यामं पाद्माख्यं पितवासस्यं कदम्बमालिनं कुष्ठं ध्यातां अस्ति दुर्गते। ॐ हरे ॐ। तथा ॐ हस्ते महागणाधिपते नमः। गणेशं स्मरण करोतु। ॐ हरे ॐ। ॐ हरे ॐ खारवास्तलतनु गजेन्द्रवदनं लम्बोदरं।